श्रीमन्महागणाधिपतये नमः श्वेताङ्गम् श्वेतवस्त्रम् सितकुसुमगणैः पूजितम् श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरतरुविमले रत्नसिंहासनस्थम् दोर्भिः पाशाङ्कुशाब्जाभयवरमनिशम् चन्द्रमौलिम् त्रिनेत्रम् ध्यायेच्छान्त्यर्थमीशम् गणपतिममलम् श्रीसमेतम् प्रसन्नम् खर्वम् स्थूलतनुम् गजेन्द्रभदनम् लम्बोदरम् सुन्दरम् प्रस्यन्दन्मदगन्धलुब्धमधुपम् व्यालोलगण्डस्थलम् दन्ताघातविदारितारिरुधिरैः सिन्दूरशोभाकरम् वन्दे शैलसुतासुतं सुतम् गणपतिम् कामदम् अभयवरदहस्तः पाशदन्ताक्षमाला श्रेणि मुद्गरं मोदकम् च फलमधिगतसिंहः पञ्चमातङ्गवक्त्रो गणपतिरतिगौरः पातु हेरम्बनामा अलिमण्डलमण्डितगण्डतलम् तिलकीकृतकोमलचन्द्रकलम् करघातविदारितवैरिबलम् प्रणमामि गणाधिपतिम् जटिलम् श्वेतम् श्वेतविलेपमाल्यभजनम् वामेन रक्तोत्पलम् बिभ्रत्या प्रिययेतरेण तरसाश्लिष्टम् प्रसन्नाननम् हस्ताभ्यामभयम्बरम् च दधतम् शम्भुस्वरूपम् परम् हालालोहितलोचनोत्पलयुगम् ध्यायेत् शिरस्थम् गुरुम् बीजापूरगदेक्षुकार्मुगरुजा चक्राब्जपाशोत्पल ब्रीह्यग्रस्वविषाणरत्नकलश प्रोद्यत्कराम्भोरुह ध्येयो वल्लभया सपद्मकरया श्लिष्टोज्ज्वलद्भूषया विश्वोत्पत्तिविपत्तिसंस्थितिकरो विघ्नेश इष्टार्थदः तरणिशतसवर्णम् कर्णघूर्णद्विरेफा वलिवलितकपोलोद्दामदानाभिरामम् गिरिशगिरिसुताभ्यां लालितम् नित्यमङ्के स्वजनभरणशीलम् शीलये विघ्नराजम् मानाबनोदनविनोदन ते गिरीशे भासे सङ्कुचितयो रुचितं तदिन्दोः भेत्तुम् भवानि निशितम् दुरितं भवानि नम्रीभवानि घनमङ्घ्रि सरोजयोस्ते तद्दिव्यमव्ययम् धाम सारस्वतमुपास्महे यत्प्रसादात् प्रलीयन्ते मोहान्धतमसक्षट अथ श्रीमहागणपति सहस्रनामस्तोत्रम् व्यासोवाच कथम् नाम्नाम् सहस्रम् तम् गणेश उपदिष्टवान् शिवदम् तन्ममाचक्ष्व लोकानुग्रहतत्पर ब्रह्मोवाच देवः पूर्वम् पुरारातिः पुरत्रयजयोद्यमे अनर्चनात् गणेशस्य जातो विघ्नाकुलः किलो मनसा सोबिनिर्धार्य ददृशे विघ्नकारणम् महागणपतिम भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपाय मपृच्छदपरिश्रमम् सन्तुष्टः पूजया शम्भोर् महागणपतिः स्वयम् सर्वविघ्नप्रशमनम् सर्वकामफलप्रदम् ततस्तस्मै स्वयम् नाम्नाम् सहस्रमिदमब्रवीत् असत्य गणेश दिव्य सहस्रनाम अमृत स्तोत्रमाला मंत्रस्य श्री महागणपति ऋषिः श्री महागणपति देवता नानाविधानि चन्तांसि हुं इति बीजं तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम् सकलविघ्नविनाशनद्वारा श्रीब्रह्मणस्पतिप्रीत्यर्थम् महागणपतिप्रीत्यर्थम् जपे विनियोगः अथ करन्यासः गणेश्वरो गणक्रीड इति अङ्गुष्ठाभ्याम् नमः कुमारगुरुरीशान इति तर्जनीभ्याम् नमः ब्रह्माण्डकुम्भश्चिद्भ्योमेति मध्यमाभ्याम् नमः रक्तो रक्ताम्बरधर इत्यनामिकाभ्याम् नमः सर्वसद्गुरुसंसेव्य इति कनिष्ठिकाभ्याम् नमः लुप्तविघ्नः स्वभक्तानाम् इति करतलकरपृष्ठाभ्याम् नमः अथ हृदयादिन्यासः छन्दश्छन्दोद्भव इति हृदयाय नमः निष्कलो निर्मल इति शिरसे स्वाहा सृष्टिस्थितिलयक्रीड इति शिखायैव षट् ज्ञानं विज्ञानमानन्द इति कवचायहुम् अष्टाङ्गयोगफलहृदिति नेत्रयाय वौषट् अनन्तशक्तिसहित इति अस्त्राय फट् भूर्भुवः दिग्बन्धः अथ ध्यानम् गजवदनमचिन्त्यम् तीक्ष्णदंष्ट्रम् त्रिनेत्रम् बृहदुदरमशेषम् भूतिराजम् पुराणम् अमरवरसुपूज्यम् रक्तवर्णम् सुरेशम् पशुपतिसुतमीशम् विघ्नराजम् नमामि सकल विघ्न विनाशन द्वारा श्री महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः श्री गणपति रुवाच ओम गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंतो वक्रतुंडो गजवक्ो महोदर धूम्रवर्णो विकटो विघ्ननाशन सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजानन भीम प्रमोद आमोद सुरानंदो मदोत्कट हे रंब शंबर लंबकर्णो महाबल नंदनो लंपटो भीमो मेघनादो गणंजय विनायको विपाक्षो वीर महागणपतिर महागणपतिर्बुद्धिप्रिय क्षिप्र प्रसादना रुद्र प्रिय गणाध्यक्ष उमापुत्रो घनाशन कुमार गुरुरीशान पुत्रो मूषक वाहन सिद्धि सिद्धिपति सिद्ध सिद्धि विनायक अविघ्नस्तुम्बरुहु सिंहवाहनो मोहिनी प्रिया कटंकटो राजपुत्रा शाकला सम्मितो मिता कुशमांड सामसंभूतिर दुर्जयो दुर्जयो जया भूपतिर भुवनपतिर भूतानाम पतिर विश्वकर्ता विमुखो विश्व निधिगुण कव कवीना मृषभो ब्रह्मण्यो ब्रह्म वि्येषराजो निधिपतिर्धि प्रियपति प्रिय हिरमयुरास्थ सूर्यम्डल कराहति ध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्केलिकुतुकी मुक्तिदः कुलपावनः किरीटी हारी, वनमाली मनोमयः वैमुख्यः तदैत्यश्रीः पादाहति जितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत् प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः श्याम दशनो भालचंद्रो योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणधिराजो विजयः स्थिरो गजपतिर्धी देवदेवः स्मरः प्राणदीपको वायुकलक वरदो नादो नाद भिन्न महाचल वराहरदनो मृत्युंजय व्याघ्राजिनाबर इच्छाशक्ति दैत्य दैत्यमर्दन शंभु वक्त्रो ध्ववा शंभु को शंभु हास्यभू हु शंभु ते जा शिवाशोकाहारी गौरी सुखाबा उमांग गौरी ते जो भू स्वर्धनी भवा यज्ञकायो महानादो गिरिवर्षमा शुभानना सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुपश्रुति ही ब्रह्मांड कुम्भचित वियोम भाला सत्य शिरोरुहा जगन मंगलयोन मेश निमेशो ग्न्यर्कसो मद्रिके गिरीदो धर्मा धर्मोष्ठ साम बृि गृहर्षदनो वाणी जिह्वो वासवनासीक भ्रू मध्य करो ब्रह्म विद्या कुलाचलां सह घंटो रुद्रशिरोधरः नदभुजः सर्पाङ्गुलीकस्तारकानखः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोऽर्णवोदरः कुक्षिस्थ यक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलोरुर्दस्रजानुकः पातालजङ्घो मुनिपात् कालाङ्गुष्ठस्त्रयी ज्योतिर्मण्डललाङ्गुलो ज्योतिर्मण्डललाङ्गूलो हृदयालान् निश्चलः हृत्पद्मकर्णिका शाली यत्केवर सद्भ्यान निगढ़ पूजा वारी निवाता प्रतापी काश्यपो मंता गणको बिष्टी वली यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः चिंतामणिवीपति कलद्रुम बनाल रनमध्यस्थो रन सिंहासनाश्रय तीव्रशिरोधो ज्वालिनी मौली नंदनपीठश्रीर्भोगद भूषितासन सकामदाइनी स्फुदुग्रसनाश्रय तेजोवतीशिरोन सत्या बंसी सबिघ्ननाशिनी पीठ सर्वशक्ंबुजय लिपि पद्मा सनाधारो बन्धा मत्रयालयः उन्नतप्रपदो गुणगुल्फा समृतपार्श्निका पीनजंगा श्लिष्टजानुः स्थूलोरुः प्रोन्नमत कटि हि निम्ननाभि स्थूलकुक्षि हि पीन पीनबक्षा पीन पीनस्कंध कंबुकंठो लंबोष्ठो लंब भग्न भगनवामरदस्तुंग स्यद्तों महानु ह्रस्वनेत्र शूर्पकर्णो निबिडमस्तक स्तवकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदरावन्धः सर्पराजोत्तरछद रक्तो रक्ताबरधरो रक्तमालाभूषण रते क्षण रक्त रक्तताल्वोष्ठ प्लव श्वेता श्वेताबरधर श्वेता

शांगी बीजपुरी ग शुभांगो लोकसारंग सुतंतुस्तंुवर्धन किरीटी कुंडली ही वनमी शुभांगद इक्षुचापर शूली चक्रपाणिः सरोजभृत् पाशी धृतोत्पलः शालिमञ्जरीभृत् स्वदन्तभृत् भ्रित। कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्री कम्बुधरो धृताकुशमूलकम्रफलशूतकृत्ठारवान्कर स्थस्वर्ण घटी पूर्णरत्वर्षक भारतीसुंदरीनाथो विनायकति महालक्ष्मी महालक्ष्मीप्रियतमः सिद्धलक्ष्मीमनोरमः पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराहवामाङ्गो पश्चिमः आमोदमोदजननः सम्प्रमोदप्रमोदनः संवर्धित महावृदि सिद्धि प्रवर्धन दंत मुख्य सुमुख कांदिताश्रय मदनावत्याश्रिताघ्रिवैमुख्य दुर्मुख विघ्न सल्लव सर्वोन्नत मदद्रव शक्ति द्राविणीशक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुधारा मदोन्नादो महाशंख निधि प्रिय न मद्दसुमती मल महापदि प्रभु सर्वद्गुरसंसेब्य शोचिष्केश देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधिक् ऐरावतादिसर्वाशावारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जयाजय परिकरो विजया विजया विजयाविजयाबह अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनीकृतोल्लासः शौण्डीसौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छा शक्ति निशेविता सुभगा संश्रित पदो ललिता ललिता श्रेया कामिनी पालना काम कामिनी केलीला लिता सरस्वत्याश्रयोग गौरी नंदना श्री निकेतना गुरु पदो वाचा सिद्धो वागीश्वरी पति नलिनी कामुको बामारा ज्येष्ठा मनोरम रौद्री मुद्रित पजो हुंबीजस्ंगशक्ति कह जननत्राणः

अनपयन नृष्टि प्रमे जरामर रच्युतो प्रतिहतिरच्युमृतम्क्षर अप्रतर्क्यो जय्यो नाधारो नामयो मलह अमेयरदोरोसम अनाकारोब्धिम्यलघ्नों व्यक्त आधारपीठ आधार आधाराधेय वर्जि आखुकेतन आशा पूरक आखु महारथ इक्षुसागर मध्यस्थ इक्षुक्षण ला इक्षु चापातिरेक श्रीरिक्षुचाप निषेवितः इन्द्रगोपसमानश्रीरिन्द्रनील समद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इद्मप्रिय इडाभाग इडावानिन्दिरा प्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेऽप्सितः ईशानमौलिरीशान ईशानप्रिय ईतिहा ईषणात्रयकल्पान्त ईहामात्रविवर्जितः उपेन्द्र उडुभिन्मौलि रुडुनाथकरप्रियः उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः ऋग्यजुः रिद्धिसिद्धि ऋद्धिसिद्धिसमर्पकः ऋजुचित्तैकसुलभो ऋणत्रय विमोचनः लुप्तविघ्नः स्वभक्तानाम् लुप्तशक्तिः सुरद्विषाम् लुप्तश्रीर्विमुखार्चानाम् लूता विस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः एजिताखिल दैत्यश्रीरेधिताखिल संश्रयः ऐश्वर्यनिधिरैश्वर्य मैहिकामुष्मिकप्रदः मयिकामुष्मिकप्रदः ऐरम्मदसमोन्मेष ऐरावतसमाननः ओङ्कार वाच्य ॐकार ओजस्वानोषधीपतिः औदार्य निधि रौद्धत्यधैर्य औन्नत्य निस्समह अंकुशः सुरनागा नामंकुशाकारं संस्थितः अह समस्त विसर्गांत पदेशु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्म साक्षी कर्म कर्ता कर्मा कर्म फलप्रदंबगोलकाकार कूष्मांडगणनायक का, कारुण्य देह कपल कथकसूत्रभृत्ग प्रिय खान्तान्तःस्थ खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्बाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरुर्गुरु गुरु घामाली घटकुंभो घटोदरवाच्योकारो नकार कारशुण्डभृत् कार चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिश्चर्बणलालसः छन्दश्छन्दोद्भवश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः जगदियों साक्षी, जगदीशो जगन्म जप्यो परो जाप्यो जिह्वा सिंहासन प्रभु श्रवदोल्द्धान झंकारीिभ्रमराकुटम्रव टङ्कारमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौङ्कोढुण्डिविनायकः तत्त्वानाम् प्रकृतिस्तत्त्वम् तत्त्वम् पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुः स्थाणुप्रियः स्थाता स्थावरम् जङ्गमम् जगत् दक्षयज्ञप्रमथनो दाता दानं दमो दया दयावान् दिव्यभिभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः धनम् धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानम् ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः नन्द्यो नन्दिप्रियो नादो नाद मध्य प्रतिष्ठित निष्कलो निर्मलो नित्यो नित्या नित्यो निरामय परम व्योम परम परमात्मा परमपदम् पदम परात्पर पशुपति पशुपाश विमोचन पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः वाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः करो बृहन्नाग्र्य ची लक्ष्मी को भर्गो भद्रो भगवान भक्ति सुलभो भूतिदो भूतिभूषण भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः मेखलाहीश्वरो निवेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रंजको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्य लयस्थो लड्डुकप्रियः लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो बह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता मुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवश्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्म शमप्राप्यः शक्ति शास्ता शिखाग्रनिलयः शरण्यः शम्बरेश्वरः षड्रितुकुसुमश्रग्वी षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम् सृष्टिस्थिल सुरकुंजरभेद सिूरतमकुंभ साक्षी साक्षीसमुद्रमथन स्वयं स्वक्षिण स्वतंत्र सत्यसकल ्र सुखी हंसो हस्तिशाचीशो हवनम हव्यक्युक् हव्यं हुत प्रि हृष्टो हृलेखा मंत्रग क्षेत्र क्षमा भर्ता क्षमा क्षमरायण क्षिप्र्मक क्षेमंद क्षोणीसुरद्रुम धर्मद कामदाता सौभाग्यवर्धन विद्यादो विभवदो भुक्ति मुक्तिफल आभिू्यको वीरश्रीप्रदो विजयप्रदश्यको गर्भदोष पुत्रपौत्रद मेधाद शोकहारी दौर्भाग्यनाशन प्रतिवादी मुखस्तंभिप्रदन पराभिचारशमन दुःखहाबन्धमोक्षदः लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परक्षणः घटीमुहूर्तः प्रहरो दिवानक्तमहर्निशम् पक्षो मासर्त्वयनाब्द युगम् कल्पो महालयः राशिस्तारातिथिर्योगो वारः लग्नम् लग्नं होराकालचक्रम् मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालः सृष्टिः स्थितिर्विश्वम् स्थावरम् जङ्गमम् जगत् भूरापोऽग्निर्मरुद्भ्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदा शिवः त्रिदशाः पितरः सिद्धा यक्षारक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैला भूतम् भव्यम् भवोद्भवः साङ्ख्यम् पातञ्जलं योगम् पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वम् काव्यनाटकम् वैखानसम् भागवतम् मानुषम् पाञ्चरात्रकम् शैवम् पाशुपतम् कालामुखम् भैरव शासनम् शाक्तम् वैनायकम् सौरम् जैनमार्हत संहिता सदसद्व्यक्तमव्यक्तम् सचेतनमचेतनम् बन्धो मोक्षः सुखम् भोगो योगः सत्या मनुर्महान स्वस्ते होम फट् स्वधा स्वाहा श्रौषट बहुषट वशं नमः ज्ञानं विज्ञानमानन्दो बोधः संबित समो समः एक एकाक्षराधार एकाक्षर परायणः एकाग्रधीरे कबीर एकोनेकस्वरूपधृक् द्विरूपो द्विभुजो द्वक्षो द्विरदो द्वीपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधामात्रिकरस्त्रेता त्रिकरस्त्रेता त्रिवर्ग्गफलदायका त्रिगुणात्मा त्रिलोकादिस्त्रिशक्ति शस्त्रिलोचना चतुर विधापचो वृत्ति परिवृत्ति प्रवर्तका चतुर बाहुस चातुर चतुर विधो पाय मयस चतुर्थी चतुर पूजन प्रेतस चतुर्थी तथे संभवः पंचाक्षरात्मा पंचात्मा पंचास्यः पंचकृत्तमहः पंचाधारः पंचावर्णः पंचाक्षरपरायण पंचताल पंचक पंच प्रणबात्रिक पंच ब्रह्मयस्फूर्ति पंच वि प्रिय पंचबाण शटकोण पीठा, शटचक्रधामा, शटग्रंथीभेद कहा, शटंगद्वान्त विद्वान् से, शटंगुला महाह्रदा, शंडमुखा, शंडमुखा भ्राता, भयभंजनः षट् षट्कर्मा षट्गुणः षडरसः श्रयः सप्त पाताल चरणः सप्तद्वीपोरुमण्डलः सप्तस्वरलोकमुकुटः सप्तसप्ति वरप्रदः सप्तांगराज्यसुखदः

अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृद् अष्टपत्राम्बुजासनः अष्टशक्तिसमान प्रवर्धनः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरव सेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत् हविः प्रियः अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दश दिक्पति दशाध्यायो दश प्राणो दशेन्द्रिय नियामकः दशाक्षर महामंत्रो दशाशाब्यापि विग्रहः द्वादशाद्विदशाष्टादि दोर्दण्डास्त्रनिकेतनः त्रयोदश विधाभिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दश चतुर्दशाद्यविद्याढ्यश्चतुर्दश जगत्पतिः साम पंचद पंचादशी शीताशु तिथि तिथिंचदारिथ्या पंचदर्चि षोडशाधार निलय षोडशस्वरिगशदावास षोडशेंदुकलात्त्मक कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश द्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधी सृष्टिरष्टादशविधिः स्मृतः अष्टादश लिपिव्यष्टि समष्टिज्ञानकोविदः अष्ट संपत्ति रष्ट दश विजातीकृत एक बिम्षा पुमाने कबिंशत्यंगुली पल्लवा चतुर तत्वात्मा पंच बिम्शाक्य पुरुषा सप्त बिम्शति योगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरसंश्रयः पञ्चाशदक्षरश्रेणी पञ्चाशद् रुद्रविग्रहः चतुःषष्ठिमहासिद्धियोगिनीबृन्दवन्दितः न मदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः चतुःषष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्ठि क्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायते क्षण शतानीक शतमख शतधाराबरायु सहस्रपत्र सहस्रफणिभूषण सहस्रशीर्षापुष सहस्राक्ष सहस्रप सहस्रनाम संस्तुत सहस्रार्षला दश सहस्रफणि अष्टाशीति अष्टीतिसहस्राद्य महर्षिस्त्र पाठि लक्षाधार प्रियाधारो लक्षा धार मनो माया चतुर लक्षा जप प्रेतस चतुर लक्षा प्रकाश कहा चतुरशेति देह समस्थिता कोटि सूर्य प्रतिकाशा कोटि चंद्रांशु सप्तकोटि शिवोद्भवादिवैनायकंधर सप्तोटिमहामंत्रिता मंत्र वयव्युतियस्त्रिशोटिसुरश्रेणी प्रणतपादुक अनता स्योनशुभदायक अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तो मुनिसंस्तुतः इति वैनायकम् नाम्ना सहस्रमिदमीरितम् इदम् ब्राह्मे मुहूर्ते यः पठति प्रत्यहम् नरः करस्थम तस्य सकलै मैहिका मुष्मिकं सुखं आयुरा आरोग्यम ऐश्वर्यं धैर्यं शौर्यं बलम् यशः मेधा प्रज्ञा धृति कांति सौभाग्यमभिरूपता अभिरूपता सत्यं दया क्षमा क्षान्तिर्दाक्षिण्यम् धर्मशीलता जगत संबननं विश्वसंबादो वेदपाठवम सभापांडित्यम औदार्यम गांभीर्यम ब्रह्मवर्चसं ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादि वृद्धिश्च सकृदस्य जपात भवेत वश्यं चतुर्विधं विश्वं जपातस्य प्रजायते राग्यो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थे स दासस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षग्रहभयापहम् साम्राज्यसुखदम् सर्व सपत्नामदमर्दनम् समस्तकलहध्वंसि दग्धबीजप्ररोहणम् दुःस्वप्नशमनम् क्रुद्धस्वामिचित्तप्रसादनम् षड्वर्गाष्टमहासिद्धि त्रिकालज्ञानकारणम् परकृत्य प्रशमनम् पारा चक्र प्रमर्दनं संग्राममार्गे सर्वेषामिदमेकम् जयाबहम सर्वबंध्यत्वदोषघ्नं गर्भरक्षैककारणम् का पठ्यते प्रत्यहं यत्र स्तोत्रं गणपते रिदम् देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गेहम् जहाति श्रीर्यत्रायम् जप्यते स्तवः क्षयकुष्ठ प्रमेहार्ष भगन्दर विसूचिकाः गुल्मम् प्लीहानवल्मीकमतिसारम् महोदरम् कासम् श्वासमुदावर्तम् शूलम् शोभामयोदरम् शिरोरोगम् बमिम् हिक्काम् गण्डमालामरोचकम् वातपित्ताकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तु विषमम् शीतमुष्णम् चैकाहिकादिकम् इत्याद्युक्तमनुक्तं बा रोगदोषादिसंभवं सर्वं प्रशमयत्याशु स्तोत्रस्यस्य सकृज्जपः प्राप्यतेस्या जपात् सिद्धिः स्त्री शूद्रैः पतितैर्पि सहस्रनाम मन्त्रोयं जपितव्यः शुभात महागणपते स्तोत्रम् स्त्र महा प्रजपन्नीद्चया सकला भोगापुज्येह पार्थिवा मनोरथफलिव्योमयानोरमे चंद्रेन्द्र भास्करेन्द्र ब्रह्म शर्बादिसद्मसु कामरूपः कामगतिः कामदः कामदेश्वरः भुक्त्वा यथेप्सितान्भोगानभीष्टैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवाभ्याम् कृपया पुत्रनिर्विशेषम् चलालितः शिवभक्तः पूर्णकामो गणेश्वरबरात्पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञान वैराग्य संयुतः निरंतरे निरावाधे परमानन्दसं गीते विश्वो तीरणे परे पूर्णे पुनरावृत्ति वर्जिते लीनो वैनायके धामनि रमते नित्य निर्वृते यो नाम भिरहुतैर दत्तैः पूजये दर्चये नरः राजानो वश्यताम् यान्ति रिपवो यान्ति दासताम तस्य या सद्यन्ति मन्त्रणां दुर्लभाश्चष्टसिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम नवस्येमासि शुक्लायां चतुर्थ्याम मम जन्मनि दुर्बाभिर्नामभि पूजाम तर्पणं विधिवच्छरेत अष्टद्रव्यैर्विशेषेण कुर्याद्भक्ति सुसंयुतः तस्येप्सितम् धनम् धान्यमैश्वर्यम् विजयो यशः भविष्यति न सन्देहः पुत्रपौत्रादिकम् सुखम् इदम् प्रजपितम् स्तोत्रम् पठितम् श्रावितम् श्रुतम् व्याकृतं चर्चितं ध्यातं विमृष्टं अभिवन्दितं इहा मूत्र च विश्वेशाम् विश्वेश्वर्यप्रदायकम् स्वच्छन्दचारिणाप्येश येन संधार्यते स्तवः स रक्षते शिवोद्भुतेइर गणैः रध्यष्ट लिखितम् पुस्तकस्तोत्रम् मन्त्रभूतम् प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम् दानैरशेषैरखिलैर्व्रतैश्च रखिलैर्मखैश्च न तत्फलम् विन्दति यद्गणेश सहस्रनामस्मरणे न सद्यः एतन्नाम्नाम् सहस्रम् पठति दिनमणौ प्रत्यहम् प्रोज्जिहाने सायम् माध्यन्दिने वा त्रिशवणमथवा संततं बाजनो यह सस्यादै श्वरिया धुरिया प्रभावती भजसाम कीर्तिमुच्छयि स्तनोति दारिद्र्यम् हंति विश्वम् वशायती सूचिरम बढ़ते पुत्र पाउत्री अकिंचनों नियतो नियतासना प्रजापंचचतुरो मासान गणेशार चनतत्परा दरिद्रताम समुन्मूल्य। सप्त जन्मानुगामपि लभते महतीं लक्ष्मी मिथ्याज्ञा पारमेश्वरी आयुष्यम्बीतरोगम् कुलमतिविमलम् सम्पदश्चार्तिनाशः कीर्तिर्नित्यावदाता भवति खलु न वा कान्तिरव्याजभव्या पुत्राः सन्तः कलत्रम् गुणवदभिमतम् यद्यदन्यच्च तत्तन् नित्यम् यः स्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम् गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः अमोघसिद्धिरमिता मन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः कविः काश्यपो नन्दनो वाचा सिद्धो ढुण्ढिर्विनायकः मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान् उपायनम् ददेद्भक्त्या मत्प्रसादम् चिकीर्षति वत्सरं विघ्नराजोऽस्य तथ्यमिष्टार्थसिद्धये यस्तौति मद्गतमना ममाराधनतत्परः स्तुतो नाम्ना सहस्रेण तेनाहं नात्र संशयः नमो नमः सुरवरपूजिताङ्घ्रये नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलदयैकसिद्धये नमो नमः करिकलभाननायते गणरचित किङ्किणीगणरचितचरणः मदजल लहरी मदजललहरी कलितकपोलः शमयतु दुरितम् गणपतिनाम्ना इति श्रीगणेशपुराणे उपासनाखण्डे गणेश संबादे ईश्वरगणेशसंवादे श्रीमन्महागणपतिसहस्रनाम मालामन्त्रात्मकस्तोत्रम् सम्पूर्णम् श्रीगणपत्यार्पणमस्तु हरिः ॐ तत्सत् हरिः ओ